Please like, share, and comment. Like to show your support. Comment below. We would love to hear your thoughts. Share this video with friends who might enjoy it too. Subscribe and turn on notifications so you never miss an update. Your support means a lot for us. Thank you. इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना नवदिल्ल्यां भारत मोबिलिटी ग्लोबल एक्सपो इत्यस्य उद्घाटनं कृतम्। तेन हरित प्रौद्योगिकी मेक इन इंडिया इत्युभाभ्याम् अभियानाभ्यां बलं प्रदत्तम्। आर्थिक विषयक केन्द्रीय मन्त्रिमण्डलेन राष्ट्रिय इस्पात निगम लिमिटेड इत्येतस्मै 11 सहस्रकोटिरूप्यकाणां पुनरुद्धार संग्रहणाय स्वीकृतिः प्रदत्ता। राष्ट्रपतिः द्रौपदी मुर्मुः अद्य नवदिल्ल्यां राष्ट्रपतिभवने राष्ट्रिय खेल पुरस्कारान् प्रदत्तवती। विदेश मन्त्रालयेन सूचितं यत् भारतं बांग्लादेशेन सह मैत्रीपूर्णं सम्बन्धं वाञ्छतीति। पाकिस्तानदेशस्य पूर्व प्रधानमन्त्रिणे इमरान खानाय अल कादिर ट्रस्ट इत्यनेन सम्बद्धे भूम्यावण्टन भ्रष्टाचार प्रकरणे 14 वर्षाणां कारावासदण्डः श्रावितः। अपि च ऑस्ट्रेलिया ओपन टेनिस प्रतिस्पर्धायां भारतीयः क्रीडकः रोहन बोपन्नाः चीनदेशीयेन क्रीडकेन झांग शुआई इत्येतेन सह मिश्रित युगल द्वन्द्वीये चक्रे समाविष्टवान्। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना नवदिल्ल्यां भारत मोबिलिटी ग्लोबल एक्सपो इत्यस्य उद्घाटनं कृतम्। तेन हरित प्रौद्योगिकी मेक इन इंडियेति अभियानेन सह प्रशासनस्य समर्थन विषयादिषु बलं ददता मोबिलिटीति जंगमक्षेत्रे निवेशस्थलत्वेन भारतस्य संभावनानां समुल्लेखो विहितः। आज का भारत एस्पिरेशन से भरा हुआ है। यही एस्पिरेशंस हमें भारत की ऑटोमोटिव इंडस्ट्री में दिखाई देती है। बीते साल में भारत की ऑटो इंडस्ट्री करीब 12% की ग्रोथ से आगे बढ़ी है। मेक इन इंडिया, मेक फॉर द वर्ल्ड के मंत्र पर चलते हुए अब एक्सपोर्ट भी बढ़ रहा है। प्रधानमन्त्रिणा विषयोऽयं सबलं प्रतिपादितः यत् मोबिलिटी क्षेत्रे उज्ज्वल भविष्याकांक्षिभ्यः निवेशकेभ्यः भारतदेशः एकः उत्तमः गन्तव्यः अस्ति। वर्षेऽस्मिन् भारत मोबिलिटी एक्सपो इत्यस्य विस्तारविषये प्रकाशं पातयन् श्रीमोदी अवदत् यत् गतवर्षे 800 प्रदर्शकैः भागो भजितः। 1.5 लक्षाधिकैश्च जनैः एक्सपो इत्यस्य परिभ्रमणं कृतमासीत्। अस्य वर्षस्य भारत मोबिलिटी ग्लोबल एक्सपो इत्यस्य विषयोऽस्ति सीमापारं भविष्यस्य ऑटोमोटिव मूल्यशृङ्खलायाः सह निर्माणमिति। समागमेऽस्मिन् अस्य मासस्य 19 दिनाङ्कतः 22 दिनाङ्कपर्यन्तं सर्वेभ्यः आगन्तुकेभ्यः निःशुल्क प्रवेशो विद्यते। आयोजनञ्च नवदिल्ल्याः भारतमण्डपम् इत्यत्र वर्तते। राष्ट्रपति पदासीना द्रौपदी मुर्मुः अद्य नवदिल्ल्यां राष्ट्रपतिभवने 24,200 राष्ट्रिय खेल पुरस्कारान् प्रदत्तवती। विश्व चतुरंग विजेता डी गुकेशः, पेरिस ओलंपिक क्रीडायां पदकद्वय विजेत्री मनु भाकरः, पुरुष हॉकी दलनायकः हरमनप्रीत सिंहः, पेरिस पैरालंपिक क्रीडायां स्वर्ण पदक विजेता प्रवीण कुमारः च प्रतिष्ठितेन मेजर ध्यानचंद खेल रत्न पुरस्कारेण अलंकृताः अभवन्। अवधेयं वर्तते यत् क्रीडाक्षेत्रे 4 वर्षेषु क्रीडकस्य अद्भुतस्य उत्कृष्टस्य च प्रदर्शनस्य कृते अयं पुरस्कारः प्रदीयते। पैराशूटिंग प्रशिक्षकः सुभाष राणा, लक्ष्यभेदक क्रीडा प्रशिक्षकः दीपाली देशपांडे, हॉकी प्रशिक्षकः संदीप सांगवानः, बैडमिंटन प्रशिक्षकः एस मुरलीधरन इत्येषः, पादकन्दुक प्रशिक्षकः अरमान्दो अग्नेलो कोलाको च प्रतिष्ठितेन द्रोणाचार्य पुरस्कारेण सम्मानिताः। अपरत्र अर्जुन पुरस्कारः 32 क्रीडकेभ्यः प्रदत्तः। अवधेयं वर्तते यत्
अर्जुन पुरस्कार प्राप्त क्रीडकेषु क्रीडिका ज्योति याराजी तथा च अन्नुरानी मुष्टामुष्टि पदक विजेत्र्यौ नीतू स्वीटी इत्येषा च चतुरंग क्रीडकः वांटिका अग्रवालः हॉकी क्रीडकाः सलीमा टेटे अभिषेकः संजयः जर्मान प्रीत सिंहः सुखजीत सिंह च सन्ति। चण्डीगढ़ विश्वविद्यालयः खेलो इंडिया विश्वविद्यालय क्रीडासु समग्रतया सर्वोच्चं प्रदर्शनं कुर्वन् मौलाना अबुल कलाम आजाद इति पुरस्कारम् अवाप्नोत्। रूसदेशस्य सेनायां सेवारताः आहत्य 12 संख्यकाः भारतीयाः संघर्षे दिवंगताः। साम्प्रतं यावत् 16 जनाः विलुप्ताः सन्ति। अद्य नवदिल्ल्यां वार्ताहरान् संसूचयन् विदेश मन्त्रालयस्य प्रवक्ता रणधीर जायसवालः संसूचयत् यत् केरल वास्तव्यस्य विनिल बाबू इत्यस्य मृत्युः दुर्भाग्यपूर्णास्ति। मन्त्रालयेन च तस्य परिवारं प्रति शोकः प्रकटितः। श्री जायसवालः प्रोक्तवान् यत् साम्प्रतं यावत् सेनायां सेवारताः 96 भारतीय नागरिकाः भारतदेशं प्रत्यागतवन्तः। अपि च रूसदेशीयेन सेनया तेभ्यः अवकाशः प्रदत्तः। बांग्लादेशस्थितौ प्रवदन् प्रवक्ता कथितवान् यत् भारतं बांग्लादेशेन सह मैत्रीपूर्णं सम्बन्धं वाञ्छतीति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रीय गृहमन्त्री अमित शाहः अद्य मध्यप्रदेशे नूतनानाम् आपराधिकत्रयाणां विधीनां क्रियान्वयनस्य समीक्षाम् अकरोत्। मध्यप्रदेशस्य मुख्यमन्त्रिणः मोहन यादवस्य नेतृत्वे समागतेन एकेन प्रतिनिधिमण्डलेन सह गृहमन्त्री नवदिल्ल्याम् उपवेशनम् अकरोत्। उपवेशनेऽस्मिन् गृहसचिवेन गोविन्द मोहनेन सह अन्ये वरिष्ठाधिकारिणश्च उपस्थिताः आसन्। महाराष्ट्रे अद्य प्रातः पुणे नासिक राजमार्गे जातायाम् एकस्यां मार्ग दुर्घटनायां न्यूनातिन्यूनं 9 जनाः दिवंगताः। इयं दुर्घटना तदा घटिता यदा एकं टेम्पो वाहनम् एकेन मिनिवैन इत्याख्येन वाहनेन दुर्घटितम्। पुणे ग्रामीणस्य आरक्षि अधीक्षकः पंकज देशमुखः संसूचितवान् यत् मिनिवैन इति वाहनं नारायणगांव नगरं प्रति गच्छत् आसीत्। राज्यस्य मुख्यमन्त्रिणा देवेन्द्र फडणवीसेन मृतकानां परिजनान् प्रति शोकसंवेदना प्रकटयता मृतकानां परिजनेभ्यः 5 लाख रूप्यकाणां साहाय्यराशिः प्रदानाय घोषणा कृता। प्रधानमन्त्री नरेन्द्र मोदी श्वः दृश्यश्रव्य परान्तर्जालीय प्रणाल्या स्वामित्व योजनायाः अन्तर्गतं 10 राज्यानां 2 केन्द्रशासितप्रदेशयोश्च 50,000 ग्रामेषु सम्पदाधीशेभ्यः 65 लक्षाधिकं यावत् सम्पत्तिपत्राणि वितरिष्यति। प्रधानमन्त्रिणा समारब्धायाः अस्याः योजनायाः उद्देश्यं सर्वेक्षणाय उन्नत द्रोण प्रणाल्या गृहाणाम् आधिकारिकरूपेण सर्वेक्षणानि कृत्वा ग्रामीण भारतस्य आर्थिक विकासस्य संवर्धनं करणीयमिति वर्तते। श्रोतारः अधुना श्रूयन्तां महाकुंभ सम्बद्धाः वार्ताः। प्रशासनेन बृहत्तमे आध्यात्मिक समागमे पवित्रे तीर्थराज्ये प्रयागराजे श्रद्धालूनां तीर्थयात्रिणां च कृते समुचित स्वास्थ्य सौविध्यानि सेवाश्च सुनिश्चेतुं विशिष्टा व्यापकी च व्यवस्था विहिता। प्रयागराज मेलापक प्राधिकरणेन श्रद्धालूनां स्वास्थ्य सम्बद्धावश्यकतानां पूर्तये महाकुंभ मेलक क्षेत्रस्य परेड इत्येतस्मिन् क्रीडाङ्गणे 100 संख्यक शयनकक्षयुतः केन्द्रीय चिकित्सालयः तत्र स्थापितः। एतदतिरिच्य मेलापक क्षेत्रे एतस्मिन् संक्रामक रोगाणां प्रबन्धनाय 2 समर्पित चिकित्सालयौ अपि स्थापितौ। एतेषु चिकित्सालयेषु पुरुष महिला बालानां कृते गहन चिकित्सा विभाग सदृशाः नैकाः सुविधाः समेत्य आपत्कालिक सुविधाः अपि समुपलब्धाः वर्तन्ते। समाचार कक्षतः निधिः तिवारी। पाकिस्तानदेशस्य पूर्वप्रधानमन्त्रिणे इमरान खानाय अल कादिर ट्रस्ट इत्यनेन सम्बद्धे भूम्यावण्टन भ्रष्टाचार प्रकरणे 14 वर्षाणां कारावासदण्डः भ्रष्टाचार निरोधि न्यायालयेन श्रावितः। अनेनैव सह तस्य भार्यायै बुशरा बीबी इत्यस्यै च 7 वर्षाणां कारावासदण्डः श्रावितः।
इस्राएल देशीयेन प्रधानमन्त्रिणा बेंजामिन नेतन्याहू इत्यनेन अद्य पुष्टिः कृता यत् इस्राएल हमासयोः मध्ये कतरदेशे गहनवार्तानन्तरं बन्धकानां विमुक्तये अथ च गाजा Please like, share, and comment. Like to show your support. Comment below. We would love to hear your thoughts. Share this video with friends who might enjoy it too. Subscribe and turn on notifications so you never miss an update. Your support means a lot for us. Thank you.